सत्यवती आवां श्रीकृष्णस्य भक्तोऽसः, किन्तु मम पुत्रं किमर्थं अनाचारी अस्ति? किमर्थं सः दुर्व्यवहारं करोति? सत्यम्, आवां कं दोषं कृतवन्तौ? किमर्थं पुत्रः अस्मान् सर्वदा निन्दन्ति? तस्य विवाहं कुर्मः, तदा तस्य परिवर्तनं भवेत्। वृद्धो भवन्तौ अत्र वयं भवतौ गृहे सुखिनः न स्मः। आम् आर्यपुत्र, भवतः माता सर्वदा मां पीडयति। तौ दृष्ट्वा अहं क्रुद्धः भवामि। मातः पितः मम पत्न्याः सम्यक् पालनं करोतु, अवगतं वा? अस्तु पुत्र। गृहस्य सर्वं कार्यमपि भवन्तौ एव कुरुताम्। अस्तु, करिष्यावः। हरि ओम्। इदानीं मम बुभुक्षा अस्ति, पाकं सिद्धं करोतु। किं पश्यति? सा यथा वदति तथैव करोतु। आर्यपुत्र, गृहे एव भूत्वा जामीता अभवत्। कुत्रापि बहिः गमिष्यावः वा? अस्तु, ग्रामस्य जनाः सर्वे पुण्यं प्राप्तुं काशीयात्रां गच्छन्तः सन्ति, आवामपि गच्छावः। अस्तु, एतौ वृद्धौ अपि नयावः। अस्माकं वस्तूनां वहनार्थं सहायं भविष्यति। अस्तु, सिद्धः भवतु। वृद्धौ सिद्धौ भवतां काशीयात्रार्थं गमिष्यामः। अस्तु पुत्र, भवान् यथा वदति आवां तथैव करिष्यावः। अस्मान् वस्तूनि नयतु। पुत्र, आवां चलित्वा चलित्वा श्रान्तौ स्वः। पिपासा बुभुक्षा च अस्ति। मौनेन आगच्छन्तु। इतोपि कियत् दूरम् अस्ति? अहं शान्ता अस्मि आर्यपुत्र। अत्र समीपे कुक्कुटमुनेः आश्रमः अस्ति, तत्र पृच्छामः कियत् दूरम् अस्ति इति। अस्तु, आगच्छन्तु, गच्छामः। प्रणमामि ऋषिवर्य, काशीगमनमार्गः कः? इतोपि कियत् दूरम् अस्ति? प्रणमामि पुत्र, आगच्छतु। अहं न जानामि पुत्र, अहम् इतः पूर्वं तत्र कदापि न गतवान्। मम तु एतदेव पुण्यस्थलम् अस्ति। अहम् अत्रैव भवामि। अत्र आगतानाम् अतिथीनां सेवां मम मातुः पितुः सेवा एव श्रेष्ठता इति अहं मन्ये। ऋषि भूत्वा अपि काशीं न गतवान् वा? भवान् कीदृशः ऋषिः? रात्रिः अभवत्। वयम् अत्रैव तिष्ठामः। प्रातः अग्रे गमिष्यामः। अस्तु, अत्रैव तिष्ठामः। काः भवत्यः? अत्र किं कुर्वन्ति? अहं गङ्गा। वयम् अत्र प्रतिदिनम् आगच्छामः। अहं सरस्वती। वयम् अत्र प्रतिदिनं सेवां कर्तुम् आगच्छामः। अहं यमुना। वयं वृद्धस्य ऋषीणां च सेवां कर्तुं प्रतिदिनम् आगच्छामः। भवत्यः तु देवनद्यः, एतानि कार्याणि किमर्थं कुर्वन्ति? सर्वे जनाः आगत्य अस्माकं जले स्नानं कृत्वा तेषां पापं निवारयन्ति। अतः वयं मलिनाः भवामः। अत्र आगत्य वृद्धानां ऋषीणां च सेवां कृत्वा पापं निवारयामः। श्रीहरे, अहं महाघोरं पापं कृतवान्। अहं मम दोषं ज्ञातवान्। ऋषीणां वचनम् अधुना अवगच्छामि। अहं मम मात्रा पित्रा च सह तुच्छभावेन व्यवहारं कृतवान्।
भार्ये उत्तिष्ठ गृहं गमिष्यामः। अस्माकं काशीयात्रायाः आवश्यकता नास्ति। मातुः पितुः च सेवा हरिध्यानम् इति कार्यद्वयं कुर्वः चेत् देवान् पश्यामः, पुण्यं प्राप्नुमः। मातः पितः क्षमस्व, आवां बहु पापं कृतवन्तौ, अधुना आवां दोषं ज्ञातवन्तौ। सत्यम्, आवयोः क्षमां कुरुताम्। इतः परं भवतोः सेवां करिष्यामि। भवन्तौ अधुना भवतोः दोषं ज्ञातवन्तो खलु, तावता अलम्। भवतोः वचनं श्रुत्वा इदानीं बहु सन्तोषम् अनुभवामि। मातः पितः आगच्छन्तौ गृहं गमिष्यामः। ददातु, अहं नयामि। पुण्डरीका, पुण्डरीका, हे पुण्डरीका, कः भवान् किम् इच्छति? अहम् इदानीं मातापित्रोः सेवायां व्यस्तः अस्मि। भवता सह सम्भाषणं कर्तुं समयः नास्ति। भवान् अग्रे गच्छतु, नो चेत् मम आगमनपर्यन्तं तत्रैव तिष्ठतु। इष्टिकायाः उपरि स्थातुम् अर्हति। कः आगतः? अधुना पश्यामि। भगवान् श्रीकृष्णः। भवान् वा? देवः भगवान् श्रीकृष्णः आगतः इति अज्ञात्वा अहं भवतः निरीक्षणं कारितवान्। क्षमस्व देव, मां क्षमस्व। चिन्ता मास्तु पुत्र, अहं भवतः भक्त्या प्रसन्ना अस्मि। कं वरम् इच्छसि? पृच्छतु, अहं दास्यामि। किमपि मास्तु, भवान् सर्वदा अत्रैव तिष्ठतु, सर्वजनानां रक्षतु च। विठ्ठल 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 विठ्ठल। महायोगपीठे तटे भीमरक्षा वरं पुण्डरीकाय दातुं मुनीन्द्रैः समागत्य तिष्ठन्तमानन्दकन्दं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। तडीवाससं नीलमेघावभासं रमामन्दिरं सुन्दरं चित्प्रकाशं वरं कृष्णिकायां समन्यस्तपादं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। परब्रह्मलिङ्गं भजे पाण्डुरङ्गम्। शरच्चन्द्रबिम्बाननं चारुहासं लसत्कुण्डलाक्रान्तगण्डस्थलाङ्गं जपारागबिम्बाधरं कञ्जनेत्रं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। किरीटोज्ज्वलत्सर्वदिक्प्रान्तभागं सुरैरर्चितं दिव्यरत्नैरनर्घैः त्रिभङ्गाकृतिं बर्हमालावतंसं
पाण्डुरङ्ग विठ्ठल पाण्डुरङ्ग जय हरि विठ्ठल पाण्डुरङ्ग विठ्ठल विठ्ठल पाण्डुरङ्ग जय हरि विठ्ठल पाण्डुरङ्ग विठ्ठल पाण्डुरङ्ग जय हरि विठ्ठल पाण्डुरङ्ग विठ्ठल विठ्ठल पाण्डुरङ्ग जय हरि विठ्ठल पाण्डुरङ्ग विठ्ठल पाण्डुरङ्ग जय हरि विठ्ठल पाण्डुरङ्ग पंढरीनाथ पाण्डुरङ्ग पंढरीनाथ पाण्डुरङ्ग भक्तवत्सल पाण्डुरङ्ग भक्तवत्सल पाण्डुरङ्ग पंढरीनाथ पाण्डुरङ्ग पंढरीनाथ पाण्डुरङ्ग भक्तवत्सल पाण्डुरङ्ग भक्तवत्सल पाण्डुरङ्ग मुक्तिप्रदायक पाण्डुरङ्ग मुक्तिप्रदायक पाण्डुरङ्ग भवभयहारी पाण्डुरङ्ग भवभयहारी पाण्डुरङ्ग मुक्तिप्रदायक पाण्डुरङ्ग मुक्तिप्रदायक पाण्डुरङ्ग भवभयहारी पाण्डुरङ्ग भवभयहारी पाण्डुरङ्ग विठ्ठल विठ्ठल पाण्डुरङ्ग विठ्ठल पाण्डुरङ्ग जय हरि विठ्ठल पाण्डुरङ्ग जय हरि विठ्ठल पाण्डुरङ्ग विठ्ठल विठ्ठल पाण्डुरङ्ग विठ्ठल पाण्डुरङ्ग जय हरि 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 विठ्ठल अभिमन्युगणस्य छात्राः ध्रुव अक्षोभ्य आदित्यः ऋतुपर्ण श्रीहरि भार्गव युवान् मधुर धीमहि होनलु हन्विता गौरी ऋषभः समर्थः जगन्दीपः निनादलोकरे धन्विनः निनादकाश्यप् अभिरामः च भगिन्याः नाम वीणा भगिनी विद्या भगिनी च